दशमस्कन्धः अथ विषष्टितमोऽध्यायः 62nd chapter रागं विहाग। राजोवाच बाणस्य तनया मूषामुपयेतमः तत्र युद्धम् अभूद्घोरं हरिशङ्करयोर्महत् एतत् सर्वं महायोगिन् समाख्यातुं त्वमर्हसि। श्रीशुकोवाच बाणः पुत्रशतज्येष्ठो बलेरासीन् महात्मनः येन वा मनुरूपाय रयेदायि मे दिव्ये तस्योरसस्तुतो बाणः शिवभक्तिरतः सदा मान्यो वदान्यो धीमांश्च सत्यसन्धो दृढव्रतः शोणिताख्ये पुरे रम्ये स राज्यमकरोत् पुरा तस्य शम्भोः प्रसादेन किङ्करा इव ते मराः सहस्रबाहुर्वाद्येन ताण्डवे अतोषयन् मृडम् भगवान् सर्वभूतेशः शरण्यो भक्तवत्सलः वरेण छन्दयामास स्तम्भग्रे पुराधिपम् स एकदाह गिरिशम् पार्श्वस्थम् वीर्यदुर्मदः किरीटेन अर्कवर्णेन संस्पृशन् तत्पदाब्जम् तमस्येत्वा महादेव लोकानां गुरुनीश्वरम् पुंसाम् अपूर्णकामानां कामपूरामराङ्कृपम् दोसहस्रं त्वया दत्तं परं भाराय मे भवत् लोक्या प्रतियोधारं न लवे त्वदृते समम् कण्टूत्या निभृतैर्दोर्भिः युत्सुः दिग्गजानघम् आध्यायां चूर्णयन्नद्रीन् भीतास्तेऽपि प्रदुद्रुवोः तच्छ्रुत्वा भगवान् क्रुद्धः केतुस्ते भज्यते यदा त्वद्दर्पघ्नं भवेन्मूढ संयुगन्मत्समेन ते इत्युक्तः कुमतिर्हृष्टः स्वगृहं प्राविशन् नृप प्रतीक्षन् गिरिशादेशं स्ववीर्यन् अशनं कुतीः तस्योषा नाम दुहिता स्वप्ने प्राद्युम्निनारथिम् कन्या लभतकान्तेन प्रागदृष्टश्रुतेन सा तत्रत्तम् अपश्यन्ति क्वासि कान्ते दिवादिने सखीनाम् अद्य उक्तस्थौ विह्वला व्रीडिता वृषम् बाणस्य मन्त्री कुम्भाण्डः चित्रलेखा च तत्सुता सख्य पृच्छत् सखी भूपा सखी मूषां कौतूहलसमन्विता कं त्वं मृगयसे सुभ्रुः कीदृशस्ते मनोरथः हस्तग्राहं न तेऽपि राजपुत्र्य उपलक्ष्ये उषौवाच दृष्टः कश्चिन्नरस्वप्ने श्यामः कमललोचनः पीतवासा बृहद्बाहुः योषिता हृदयङ्गमः तमहं मृग एकान्तं पायित्वा अधरं मधु क्वापि यादस्पृहयतीं चित्वा मां वृजिनार्णवे चित्रलेख उवाच व्यसनन्तेऽपकर्षामि त्रिलोक्यां यदि भाव्यते तम्मानेष्ये नरं यस्ते मनोहर्ता तमादिश इत्युक्त्वा देवगन्धर्वा सिद्धचारणपन्नगा दैत्यविद्याधरान् यक्षान् मनुजांश्च यथालिखत् मनुजेषु च सा वृष्णीन शूरमानकदुन्दुभिम् यलिखद्रामकृष्णौ च प्रद्युम्नं वीक्ष्य लज्जिता अनिरुद्धं विलिखितं वीक्ष्य उषावाङ्मुखी प्रिया सोऽसौ असौ इति प्राग स्मयमाना महीपते चित्रलेखा तमाज्ञाय पौत्रं कृष्णस्य योगिनी ययो विहाय सा राजन् द्वारकां पृष्ठपालिता तत्र सुप्तं सुपर्यङ्के प्राद्युम्नं योगमास्थिता विहित्वा शोणितपुरं सख्ये प्रियमदर्शयत् सा च तं सुन्दरवरं विलोक्य मुदितानना दुष्प्रेक्ष्य स्फुटिके पुम्बीरे प्राद्युम्निनासम् परार्घ्यवासस्रग्गन्त अधूपदीपासनादिभिः पानभोजनभक्षीश्च वाक्यैः शुश्रूषयार्चितः गूढकन्यापुरे शश्वते प्रवृत्तस्नेहया तया न अर्हणान् स बुबुधे उषया पहृतेन्द्रियः तां तथा यदुवीरेण भुज्यमानामदव्रता हेतुबलक्षया चक्रुः वा प्रीतां दुरवक्षतैः पटा आवेदया चक्रुराजन्ते दुहितुर्भयम् चेष्टितं लक्षयामः कन्याया कुलदूषणम् अनपायिभिरस्माभिः गुप्तायाश्च गृहे प्रभो कन्याया दूषणं पुंभिः दुष्प्रेक्षाया च विद्महे ततः प्रव्यतितो बाणो दुहितुः श्रुतदूषणः त्वरितः कन्यकागारं प्राप्तो द्राक्षीर्यदुद्वहात् कामात्मजं ते भुवनैकसुन्दरं श्यामं शृङ्गाम्बरमं बृहद्भुजं कुन्तलद्विषाया स्मितावलोकेन च मण्डिताननम्
दिव्यन्तमक्षैः प्रियया विनृम्णया तदङ्गसङ्गस्तन कुङ्कुमस्रजम् बाह्वोददानम् मधुमल्लिकाश्रितः तस्याग्र आसीनमवेक्ष्य विस्मितः सतं प्रविष्टं मृतमाददायिभिः भटैरनीकैः अवलोक्य माधवः उद्यम्यमौर्वं परिगं व्यवस्थितो यतान्तको दण्डधरो जिगांसया जिगृक्षया तान् परितः सपत् प्रसर्पतः शुनो यदा सूकरयूतपोहनत् ते हन्यमाना भवनाद् विनिर्गता निर्भिन्नमूर्धोरुभुजा प्रदुद्रुवुः तं नागपाशैः बलिनन्दनो बली गृणन्तं सुसैन्यं कुपितो भवन्तः पूषावृशं शोकविषादविह्वलाया बद्धं निशम्य अश्रुकलाक्ष्यरौदिषी इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धबन्धो नाम द्विषष्टितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।